ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरितिमन्दोष्टूयमानोऽप्यौनो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायप्रतिमः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तिङन्ते तत्र णिच् प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र सप्तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् सप्तमे पाठे तत्र आदौ अस्माभिः तावत् रभेरशब्लिटोः लभेश्च इति सूत्रद्वयं पुरस्कृत्य विमर्शः कृतः। नाम सूत्रयोः अर्थस्तु गते पाठे एव पठितः आसीत्। तत्र विशेषेण तत्र नुमागमोपेतम् उदाहरणं लुङ्लकारे अपि दृष्टम् अररम्भत् अललम्भत् इति। ततः हि इति धातोः कुत्वनिषेधविधायकं सूत्रं हेरचङि इति यत्पूर्वं पठितं तदत्र पुनः स्मृतम्। अजीहयत् इति रूपं साधितं। जिधातोः णिन्तानि अन्यानि अपि रूपाणि उक्तानि। ततः प्राग्प्रथधातोः पठनसमये अतस्मृदृत्वरप्रथमृदस्तृस्पशाम् इति यत् सूत्रं पठितमासीत् तस्य तत्सूत्रस्थ अन्यधातून् आदायापि अस्माभिः अत्र अभ्यासस्य अदादेशव्यवस्था दृष्टा। असस्मरत् अददरत् अददरत् अतत्वरत् अपप्रथत् अमम्रदत् अतस्तरत् अपस्पशत् इति क्रमशः उदाहरणानि अत्र दृष्टानि। तत्र अददरत् इत्यत्र उक्तम् असस्मरत् अददरत् नाम सर्वत्रापि अत्र उक्तं तपरत्वसामर्थ्यादत्र लघोर्न दीर्घः इति। नाम दीर्घो लघोः इति न प्रवर्तते, अन्यथा तपरकरणवैयर्थ्यं स्यात् इति उक्तं तत्र। ततः विभाषा वेष्टिचेष्ट्योः इति सूत्रं पठितं। सूत्रस्य अर्थः दृष्टः अभ्यासस्य अत्वं वा स्याच्चं परिणम् इति। अतः तत्र वेष्टधातोः अववेष्टत् अविवेष्टत् इति अत्वविकल्पोपेतम् उदाहरणद्वयं, चेष्टधातोः अचचेष्टत् अचिचेष्टत् इति विकल्पोपेतम् उदाहरणद्वयम्, एवमेव आत्मनेपदपक्षे अपि उदाहरणद्वयं दृष्टं। नाम तत्तल्लकारे सर्वाणि रूपाणि दृष्टानि, लुङि अपि दृष्टान्येव। ततः विकल्पेन उपधाह्रस्वविधानं भ्राजभासभाषदीपजीवमीलपीडामन्यदर्शयामिति सूत्रं यत् पूर्वं पठितमासीत् तत्सूत्रे भ्राजधातुमादाय विकल्पेन उपधाह्रस्वोपेतम् उदाहरणद्वयं यद्मूले उक्तम् अबिभ्रजत् अबभ्राजत् इति। तत्र अस्माभिः सर्वाणि अपि रूपाणि आरम्भात् आन्तं दृष्टानि। ततः गतपाठे व्याख्यायाः इमाः पङ्क्तयः प्रवृत्ताः। विभाषा वेष्टिचेष्ट्योः अत्र लोपः इत्यस्मात् अभ्यासस्य इत्यनुवर्तते। अतस्मृदृत्वर इत्यतः अदिति सन्वल्लघुनि इत्यतः चङ्परे इति चङ्परो यस्मादिति बहुव्रीहिः अणावित्यार्थिकं तदाह। अभ्यासस्यात्वमिति अबिभ्रजदिति उपधाह्रस्वपक्षे लघुपरत्वात् सन्वत्वादभ्यासस्य इत्वं दीर्घो लघोः इति तु न संयोगपरत्वात् अलघुत्वात्। एतावत् पर्यन्तः व्याख्याभागः च पठितः। एतावांश्च विशेषः गते पाठे प्रवृत्तः। अयम् अस्मत्क्रमे तत्र
णिच् प्रकरणस्य सप्तमः पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्माकं क्रमे तत्र अस्य णिच् प्रकरणस्य अष्टमः पाठः आरब्धः भवति। तत्र चुरादौ पठितं वार्तिकं पुनः अत्र पठ्यमानम् अस्ति अन्यान् धातून् आदाय। किं तद् काण्यादीनां वेति वक्तव्यम् इति पूर्वं क्वचित् पठितम् आसीत् इति अहं स्मरन्नस्मि। अस्तु, तत्र अत्रैव खलु पठितं भ्राजभासभाषदीपजीवमीलपीडामन्यदर्स्याम् इत्यत्र भाष्ये इदं वार्तिकं पठितम् इत्यपि पूर्वमुक्तमासीत्, भवन्तः स्मरेयुः। तत्र भाष्ये काण्यादयः के इत्यपि तत्र परिगणिताः वर्तन्ते। काण्यादीनाम् इति षष्ठ्यन्तं पदं भवति, बहुव्रीहिः च तत्र समासः भवति, वा अव्ययम् इति अव्ययं वक्तव्यम् इति प्रथमान्तम्। तत्र व्याख्याता कथयति काण्यादीनां वेति णौचङ्ग्योपधायाः इति ह्रस्व इति शेषः। नाम णौचङ्ग्योपधायाः ह्रस्वः इत्यनेन योऽयं ह्रस्वः उच्यते सः ह्रस्वः तत्र विकल्पेन प्रवर्तते। केषां काण्यादीनाम् इति भावः। ण्यन्तकरणेति अस्तु, अग्रे ण्यन्तकणरणेति एवं मूले उक्तं खलु। ण्यन्ताः कणरणभणशरणलुपहेठाः काण्यादयः षड्भाष्ये उक्ताः इत्युच्यते। कथयति व्याख्याता कणनिमीलिने रणशब्दे भणशब्दे षणदाने लुपछेदने हेठबिबाधायाम् इति षड्धातवः ण्यन्ताः काण्यादयः भाष्ये पठिताः इत्यर्थः। समीचीनम्। अग्रे कथयति ह्वायि इति मूले पश्यन्तु। ह्वायि वाणि लोठि लापयश्चत्वारोऽधिका न्यासे। कथयति हवायि अर्थात् फञ् स्पर्धायां शब्दे च आत्वे युकी च निर्देशः कृतः अस्ति हवायि इति। वाणि अर्थात् वणशब्दे दन्त्योष्ठादिः ण्यन्तत्वेन पठितः वर्तते। हवायि इत्यपि ण्यन्तत्वेन। लुठप्रतिघाते, लोठि अर्थात् लुठप्रतिघाते इति भवति टवर्गद्वितीयोपदः। ततः लपव्यक्तायां वाचि इति चत्वारो ण्यन्ताः भाष्योक्तेभ्यः अधिकाः न्यासग्रन्थे पठिताः इत्यर्थः। काशिकाव्याख्यानपरः ग्रन्थः न्यासः इति तस्मिन् ग्रन्थे इत्यर्थः खलु। अग्रे कथयति चाणिलोटी इत्यप्यन्यत्र। चाणि अर्थात् ण्यन्तः चणधातु तद्व्याख्यातः कथयति चणदाने तालव्यादिः। लोटि अर्थात् लुटस्तेये टवर्गप्रथमान्तो भ्वादिः चुरादौ भाषार्थकोऽपि। एतावपि ण्यन्तौ द्वौ भाष्यन्यासग्रन्थाभ्याम् अन्यत्र क्वचित् ग्रन्थे पठितौ स्तः क्व काण्यादिषु इति भावः। इदं द्वादश नाम अनेन मतभेदेन काण्यादयो द्वादश इत्यर्थः। नाम मतभेदमपि पुरस्कृत्य भाष्यमतम् अन्यग्रन्थं च पुरस्कृत्य अत्र आहत्य एते द्वादश भवन्ति। एवं किल। तत्र कणधातोः उपधाह्रस्वविकल्पोपेतं लुङः रूपद्वयं मूले दृश्यते। अचीकणत् अचकाणत् इति। तत्र लुङि व्याख्यायां यः विशेषः उक्तः तत्तत्रैव द्रक्ष्यामः। आदौ तावत् कणधातोः
रूपाणि वयम् अत्र क्रमशः कथयामः। कणधातोः णिचि उपधावृद्धौ काणि इति धातुः भवति। तस्य लटि परस्मैपदपक्षे काणयति काणयतः काणयन्ति, काणयसि काणयथः काणयथ, काणयामि काणयावः काणयामः इति इमानि रूपाणि भवन्ति। ततः आत्मनेपदपक्षे काणयते काणयेते काणयन्ते, काणयसे काणयेथे काणयध्वे, काणये काणयावहे काणयामहे। ततः लिटि परस्मैपदपक्षे काणयाञ्चकार काणयाञ्चक्रतुः काणयाञ्चक्रुः काणयाञ्चक्रथ, काणयाञ्चक्रतुः काणयाञ्चक्र काणयाञ्चकार काणयाञ्चकर काणयाञ्चक्रुव काणयाञ्चकृम। समीचीनम्। भुवि लिटि काणयां बभूव काणयां बभूवतुः काणयां बभूवुः काणयां बभूविध काणयां बभूवत्थुः काणयां बभूव, काणयां बभूव काणयां बभूविव काणयां बभूविम। असि लिटि काणयामास काणयामासतुः काणयामासुः, काणयामासिथ काणयामासथुः काणयामास काणयामास काणयामासिव काणयामासिम। आत्मनेपदपक्षे काणयाञ्चक्रे काणयाञ्चक्राते काणयाञ्चक्रिरे काणयाञ्चक्रुषे काणयाञ्चक्राथे काणयाञ्चक्रुध्वे काणयाञ्चक्रे काणयाञ्चक्रुवहे काणयाञ्चक्रिमहे। ततः लोटि परस्मैपदपक्षे काणयिता काणयितारौ काणयितारः काणयितासि काणयितास्थः काणयितास्थ, काणयितास्मि काणयितास्वः काणयितास्मः। आत्मनेपदपक्षे काणयिता काणयितारौ काणयितारः काणयितासे काणयितासाथे काणयिताध्वे, काणयिताहे काणयितास्वहे काणयितास्महे। लृटि परस्मैपदपक्षे काणयिष्यति काणयिष्यतः काणयिष्यन्ति काणयिष्यसि काणयिष्यत्थः काणयिष्यथ काणयिष्यामि काणयिष्यावः काणयिष्यामः। आत्मनेपदपक्षे काणयिष्यते काणयिष्येते काणयिष्यन्ते काणयिष्यसे काणयिष्येथे काणयिष्यद्धे काणयिष्ये काणयिष्यावहे काणयिष्यामहे। ततः लोटि परस्मैपदपक्षे काणयतु काणयतात् काणयतां काणयन्तु काणय काणयतात् काणयतं काणयत काणयानि काणयाव काणयाम। आत्मनेपदपक्षे काणयतां काणयतां काणयेतां काणयन्तां काणयस्व काणयेथां काणयध्वं काणयै काणयावहै काणयामहै। लङि परस्मैपदपक्षे अकाणयत् अकाणयताम् अकाणयन् अकाणयः अकाणयतम् अकाणयत अकाणयम् अकाणयाव अकाणयाम। आत्मनेपदपक्षे अकाणयत अकाणयेताम् अकाणयन्त अकाणयथाः अकाणयेथाम् अकाणयध्वम् अकाणये अकाणयावहि अकाणयामहि। विधिलिङ्गि परस्मैपदपक्षे काणयेत् काणयेतां काणयेयुः काणयेः काणयेतं काणयेत काणयेयं काणयेव काणयेम। आत्मनेपदपक्षे काणयेत काणयेयातां काणयेरन् काणयेथाः काणयेयाथां काणयेध्वं काणयेय काणयेवहि काणयेमहि। आशीर्लिङ्गि परस्मैपदपक्षे काण्यात् काण्यास्तां काण्यासुः काण्याः काण्यास्तं काण्यास्त काण्यासं काण्यास्व काण्यास्म। आत्मनेपदपक्षे काणयिषीष्ठ काणयिषीयास्तां काणयिषीरन् काणयिषीष्ठाः काणयिषीयास्थां काणयिषीढ्वं काणयिषीय काणयिषीवहि काणयिषीमहि। तत्र लुङि ह्रस्वपक्षे सन्वद्भावत्वात् तत्र सन्यतः दीर्घोलभः इति भवति इति कृत्वा अचीकणत् अचीकणताम् अचीकणन् अचीकणः अचीकणतम् अचीकणता अचीकणम् अचीकणाव अचीकणाम। आत्मनेपदपक्षे अस्तु वदामः अचीकणता अचीकणेताम् अचीकणन्ता अचीकणथाः अचीकणेथाम् अचीकणध्वम् अचीकणे अचीकणावहि अचीकणामहि। उपधा ह्रस्वाभावपक्षे अचकाणत् अचकाणताम् अचकाणन् अचकाणः अचकाणतम् अचकाणता अचकाणम् अचकाणाव अचकाणाम। लुङि परस्मैपदपक्षे नैव आत्मनेपदपक्षे अचकाणता अचकाणेताम् अचकाणन्ता अचकाणथाः अचकाणेथाम् अचकाणध्वम् अचकाणे अचकाणावहि अचकाणामहि इति इमानि अत्र रूपाणि भवन्ति। ततः लृङ्लकारः भवति। तत्र परस्मैपदपक्षे अकाणयिष्यत् अकाणयिष्यताम् अकाणयिष्यन् अकाणयिष्यः अकाणयिष्यतम् अकाणयिष्यत अकाणयिष्यम् अकाणयिष्याव अकाणयिष्याम। आत्मनेपदपक्षे
अकाणयिष्यत अकाणयिष्येताम् अकाणयिष्यन्त अकाणयिष्यथाः अकाणयिष्येथाम् अकाणयिष्यध्वम् अकाणयिष्ये अकाणयिष्यावहि अकाणयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। तत्र मूले रूपद्वयमेव अत्र दत्तमस्ति, अतः सर्वाणि रूपाणि अस्माभिः केवलस्य तस्य एव धातोः इतः परं वक्ष्यते यस्य मूले रूपं किञ्चन दत्तं वर्तते इत्यपि अस्माभिः पूर्वमेव पठितं। कुतः इति चेत् अस्माभिः प्रायशः सर्वस्यापि धातोः रूपाणि उक्तानि सन्ति। प्रायशः न, निश्चयेन सर्वस्यापि धातोः रूपाणि उक्तानि सन्ति। ण्यन्तानां धातूनामपि पर्याप्तः अभ्यासः अस्माकं चुरादिगणे अपि जातः वर्तते। अत्रापि मध्ये मध्ये जायमानः एव अस्ति। अतः मूले यः धातुः प्राधान्येन पठितः तस्यैव सर्वाणि रूपाणि वयं वदिष्यामः। धातोः क्रियापदमपि, निष्पन्नं क्रियापदं यत् मूले पठितं वर्तते तत्सम्बद्धानि एव रूपाणि वयं वदिष्यामः। अन्येषां निर्दिष्टानां सूत्रगणसूत्रवार्तिकादिमाध्यमेन निर्दिष्टानां धातूनां तु वयं मुख्यस्थले चर्चां कृत्वा अग्रे गमिष्यामः। यथा तत्र व्याख्याता कथयति, अचीकणदिति उपधाह्रस्वपक्षे लघुपरत्वात् सन्वत्वदीर्घौ च इति विषयः प्रवृत्तः। अग्रे अचकाणदिति उपधाह्रस्वाभावपक्षे रूपम् इति। अस्तु, अयमपि विषयः प्रवृत्तः एव। आम्, तत्र रण अस्ति, तस्य राणयति रणयति इति तत्र रूपं भवति। एषः तत्र रण इति यः धातुः अस्ति सः धातुः अस्माभिः पूर्वं भ्वादिगणे पठितः। अतः अस्य अरीरणत् अरराणत् नाम तदेव उपधाह्रस्वपक्षे अरीरणत् इति भवति, तदभावपक्षे लुङि अरराणत् इति भवति। एवमेव आत्मनेपदपक्षे अपि रूपाणि अत्र ज्ञायानि। एवमेव अग्रे तत्र भण इति अस्ति, भणति, अयमपि भ्वादौ धातुः पठितः। अस्य अबीभणत् अबभाणत् इति रूपद्वयम् उपधाह्रस्वविकल्पेन। ततः अग्रे श्रण इति अस्ति। अयं श्रण इति धातुः तत्र भ्वादौ पठितः, चुरादौ अपि पठितः, गणद्वये एवं धातुः पठितः। अस्य अशिश्रणत् अशश्राणत् इति रूपम् उक्तं वर्तते। अग्रे धातुः भवति, नाम काण्यादिषु अग्रिमः धातुः भवति लुप इति। अयं लुप इति धातुः तत्र दिवादिगणे अपि पठितः, तुदादिगणे अपि पठितः। अतः अस्य अत्र प्रकृते अलूलुपत् अलूलोपत् एवं खलु। लटि तु लोपयति लोपयतः लोपयति लोपयते इति भवति, परन्तु लुङि अलूलुपत् अलुलोपत् इति भवति। ततः अग्रे हेठ इति योऽयं धातुः सः अस्माभिः चुरादिगणे पठितः आसीत्, नैव भ्वादिगणे पठितः, पुनश्च क्रियादिगणे पठितः हेठ धातुः। अस्य अजीहिठत् नाम तत्र ण्यन्तत्वात् हेठयति हेठयते इत्यादीनि रूपाणि भवन्ति। अत्र लुङि तु अजीहिठत् अजीहेठत् इति रूपद्वयं भवति, नाम तदेव उपधाह्रस्व विकल्पद्वारा एवं रीत्या एतद् रूपद्वयम् अत्र लभ्यते। तदनन्तरं षड् एते भाष्ये उक्ताः। तदनन्तरं तत्र उक्ता न्यासमतेपि केचन धातवः सन्ति खलु, ह्वायि इति अस्ति। तत्र ह्वेय इति भवति वस्तुतः धातुः। अयं भ्वादौ अस्माभिः पठितः। अस्य ह्वाययति ह्वाययते इति लिटि रूपाणि भवन्ति। ततः अस्य लुङि रूपद्वयं तदेव उपधाह्रस्वपक्षे अजूहवत् इति भवति, तदभावपक्षे अजुहावत् इति रूपं च भवति इति कश्चन विशेषः वर्तते। ततः तत्र काण्यादिषु नाम न्यासमते अग्रे वाणि इति भवति, नाम वण इति यः धातुः अयं शब्दार्थकः भ्वादिगणे पठितः, चुरादौ अपि पठितः अस्ति, नैव भ्वादिगणे एव पठितः अस्ति। अस्य वाणि इति ण्यन्तः भवति, वाणयति वाणयते इति लडादिषु। ततः लुङि ह्रस्वपक्षे उपधाह्रस्वपक्षे काण्यादिनाम् इति वक्तव्यम् इत्यनेन ह्रस्वपक्षे अवीवणत् इति भवति, तदभावपक्षे अववाणत् इति भवति। तदनन्तरं
लोठि इति धातुः पठितः। अत्र मूलतः धातुः तु लुठ् इति भवति। अयं धातुः भुवादिगणे पठितः, दिवादिगणे अपि पठितः वर्तते। अतः अस्य लोठयति लोठयते इत्यादीनि लडादिषु रूपाणि भवन्ति। लुङि तु काण्यादीनां वेति वक्तव्यम् इत्यनेन ह्रस्वपक्षे अलुलुठत् इति भवति। तदभावपक्षे अलुलोठत् इति रूपं भवति। तदनन्तरं लापि नाम न्यासकारमतेन अग्रे लापि इति भवति। अत्र मूलतः लपव्यक्तायां वाचि इति धातुः भवति। अयं धातुः अस्माभिः भुवादिगणे पठितः। लापयति लापयते इत्यादीनि लडादिषु रूपाणि भवन्ति। लुङि तु णिचि लुङि तु तत्र उपधाह्रस्वपक्षे अलीलपत् इति भवति। तदभावपक्षे अललापत् इति भवति। तदनन्तरं चाणि अर्थात् तत्र मूलतः चण इति धातुः भवति। अयं चणधातुः अस्माभिः भुवादौ पठितः। तत्र चाणयति चाणयते इत्यादीनि लडादिषु रूपाणि भवन्ति ण्यन्तानि। लुङि उपधाह्रस्वपक्षे अचीचणत्, उपधाह्रस्वाभावपक्षे अचचाणत् इति रूपं भवति। अन्तिमश्च धातुः काण्यादिषु दृश्यते तत्र लोटि अर्थात् अत्र मूलतः यः धातुः भवति सः लुट् इति भवति। विलोडनार्थकः भुवादिगणे अस्माभिः पठितः। तुदादिगणे अपि अयं धातुः पठितः। चुरादौ अपि पठितः, दिवादौ अपि पठितः। बहुत्र अयं धातुः अस्माभिः पठितः। अस्य ण्यन्तः लटि लडादिषु ण्यन्तानि लडादिषु लोटयति लोटयते इत्यादीनि रूपाणि भवन्ति। लुङि तु तावत् उपधाह्रस्वपक्षे काण्यादीनां वेति वक्तव्यमित्यनेन उपधाह्रस्वपक्षे अलूलुटत् इति रूपं भवति। तदभावे अलुलोटत् इति च रूपं तत्र भवति इति कश्चन विशेषः अत्र काण्यादिगणस्थधातुसम्बद्धः भवति। समीचीनं। ततः इदानीम् अग्रे कोऽयं विशेषः उच्यमानः अस्ति तद्विषये वयं पश्यामः। तत्र स्वप् धातोः विषये कञ्चन विशेषं कथयति ग्रन्थकारः अग्रे। सूत्रमेव पठ्यते, नाम अस्य तदेव णिचि कश्चन विशेषः अस्ति, सः ज्ञेयः आदौ, तथा एव अग्रे रूपाणि सेत्स्यन्ति। तस्य विशेषस्यापि सन्दर्भे वयं पठिष्यामः। आदौ तावत् प्रकृते स्वप् यः अयं धातुः अस्माभिः अदादिगणे पठितः, स्वपिति स्वपितः स्वपन्ति इत्यादीनि रूपाणि, स्वपिति स्वपितः स्वपन्ति स्वपिषि एवम् इत्यादीनि रूपाणि तत्र अदादिगणे यानि अस्माभिः साधितानि, तस्मात् धातोः णिच् प्रत्ययः यदि क्रियेत हेतुमण्णिच् उपधावृद्धौ च सत्यां स्वापि इति धातुः तत्र सम्पन्नः भवति। तस्य धातोः तत्र लटि परस्मैपदपक्षे स्वापयति स्वापयतः स्वापयन्ति स्वापयसि स्वापयथः स्वापयथ स्वापयामि स्वापयावः स्वापयामः इति इमानि रूपाणि भवन्ति। आत्मनेपदपक्षे स्वापयते स्वापयेते स्वापयन्ते स्वापयसे स्वापयेथे स्वापयुद्धे स्वापये स्वापयावहे स्वापयामहे इति इमानि रूपाणि भवन्ति। ततः लटि परस्मैपदपक्षे क्षन्तव्यः लिटि परस्मैपदपक्षे स्वापयाञ्चकार स्वापयाञ्चक्रतुः स्वापयाञ्चक्रुः स्वापयाञ्चकर्थ स्वापयाञ्चक्रतुः स्वापयाञ्चक्र स्वापयाञ्चकार स्वापयाञ्चकर स्वापयाञ्चकृप स्वापयाञ्चकृम। ततः भुविलिटि स्वापयां बभूव स्वापयां बभूवतुः स्वापयां बभूवुः स्वापयां बभूविथ स्वापयां बभूवथुः स्वापयां बभूव स्वापयां बभूव स्वापयां बभूविव स्वापयां बभूविम। असिलिटि स्वापयामास स्वापयामासतुः स्वापयामासुः स्वापयामासिथ स्वापयामासथुः स्वापयामास स्वापयामास स्वापयामासिव स्वापयामासिम।
आत्मनेपदपक्षे स्वापयान् चक्रे स्वापयान् चक्राते स्वापयान् चक्रिरे स्वापयान् चक्रिषे स्वापयान् चक्राथे स्वापयान् चक्रुड्वे स्वापयान् चक्रे स्वापयान् चक्रुवहे स्वापयान् चक्रुमहे। लुटि परस्मैपदपक्षे स्वापयिता स्वापयितारौ स्वापयितारः स्वापयितासि स्वापयितास्थः स्वापयितास्थ स्वापयितास्मि स्वापयितास्वः स्वापयितास्मः। आत्मनेपदपक्षे स्वापयिता स्वापयितारौ स्वापयितारः स्वापयितासे स्वापयितासाथे स्वापयिताध्वे स्वापयिताहे स्वापयितास्वहे स्वापयितास्महे। लुटि परस्मैपदपक्षे स्वापयिष्यति स्वापयिष्यतः स्वापयिष्यन्ति स्वापयिष्यसि स्वापयिष्यथः स्वापयिष्यथ स्वापयिष्यामि स्वापयिष्यावः स्वापयिष्यामः। आत्मनेपदपक्षे स्वापयिष्यते स्वापयिष्येते स्वापयिष्यन्ते स्वापयिष्यसे स्वापयिष्येथे स्वापयिष्यध्वे स्वापयिष्ये स्वापयिष्यावहे स्वापयिष्यामहे। लोटि परस्मैपदपक्षे स्वापयतु स्वापयतात् स्वापयतां स्वापयन्तु स्वापय स्वापयतात् स्वापयतं स्वापयत स्वापयानि स्वापयाव स्वापयाम। आत्मनेपदपक्षे स्वापयतां स्वापयेतां स्वापयन्तां स्वापयस्व स्वापयेथां स्वापयध्वं स्वापयै स्वापयावहै स्वापयामहै। लङि परस्मैपदपक्षे अस्वापयत् अस्वापयताम् अस्वापयन् अस्वापयः अस्वापयतम् अस्वापयता अस्वापयम् अस्वापयाव अस्वापयाम। आत्मनेपदपक्षे अस्वापयता अस्वापयेताम् अस्वापयन्त अस्वापयथाः अस्वापयेथाम् अस्वापयध्वम् अस्वापये अस्वापयावहि अस्वापयामहि। विधिलिङ्गि परस्मैपदपक्षे स्वापयेत् स्वापयेतां स्वापयेयुः स्वापयेः स्वापयेतं स्वापयेत स्वापयेयं स्वापयेव स्वापयेम। आत्मनेपदपक्षे स्वापयेत स्वापयेयातां स्वापयेरन् स्वापयेथाः स्वापयेयाथां स्वापयेध्वं स्वापयेय स्वापयेवहि स्वापयेमहि। आशीलिङ्गि परस्मैपदपक्षे स्वाप्यात् स्वाप्यास्तां स्वाप्यासुः स्वाप्याः स्वाप्यास्तं स्वाप्यास्ता स्वाप्यासं स्वाप्यास्व स्वाप्यास्म। आत्मनेपदपक्षे स्वापयीषीष्ट स्वापयीषीयास्तां स्वापयीषीरन् स्वापयीषीष्ठाः स्वापयीषीयास्थां स्वापयीषीढ्वं स्वापयीषीय स्वापयीषीवहि स्वापयीषीमहि। इति इमानि रूपाणि भवन्ति। अग्रे लुङि तावत् सम्प्रसारणसम्बद्धः कश्चन विशेषः वक्तव्यः अस्ति। तदर्थम् अत्र सूत्रं पठ्यते। तत्र स्वापेश्चङि इति षष्ठं सूत्रं वर्तते। स्वापेः इति षष्ठीविभक्तेः एकवचनान्तं भवति। च्यङि इति सप्तम्यन्तं भवति। स्वापेः इति णन्तस्य एव णन्तस्य एव निर्देशः वर्तते। तत्र सम्प्रसारणमिति मूले उक्तं खलु ण्यन्तस्य स्वपेश्च्यङि सम्प्रसारणं स्यात्। च्यङि नाम लुङः एव विषयः भवति। अतः लुङि एव इदं कार्यं प्रवर्त्स्यति इति भावः। एवं खलु ण्यन्तस्य स्वपेः च्यङि सम्प्रसारणं स्यात्। कुतः सम्प्रसारणमिति अर्थो लब्धः इति चेत् तत्र कथयति ष्यङः सम्प्रसारणम् इत्यतस्तदनुवृत्तेरिति भावः। ष्यङः सम्प्रसारणम् इत्यतः तदनुवर्तते अतः इति। ततः अग्रे तदेव इदानीं स्वपधातोः णिचि स्वापि इति भवति। स्वाप इ नाम उदावृद्धिः। लुङ् तिप् च्लि च्लेः अङ् अडागमः सम्प्रसारणं तदाश्रयञ्च कार्यं बलवति इति पूर्वं पठितं खलु। अतः द्वित्वात् पूर्वं सम्प्रसारणमेव। एवं खलु। अतः वकारस्य स्थाने उ इति सम्प्रसारणं पूर्वरूपं तत्र अ सु इ अत नैव अ सुप् इ अत द्वित्वं कृत्वा अभ्यासकार्यं कृत्वा अ सु सुप् इ अत। व्याख्याता कथयन्नस्ति खलु सम्प्रसारणं तदाश्रयञ्च कार्यं प्रतिवचनात् कृते सम्प्रसारणे द्वित्वं पूर्वरूपं सन्नुद्दीर्घौषत्वमिति भावः। तावदेव सन्नुद्भावः दीर्घश्च भवति। दीर्घो लघोः अभ्यासदीर्घः भवति। असू शुपतु इति
रूपं भवति। माता शिशुम् असूषुपत् इति। अस्वापयत् अथवा स्वापितवती इति भावः। समीचीनम्। लृञ् परस्मैपदपक्षे अस्वापयिष्यत्, अस्वापयिष्यताम्, अस्वापयिष्यन्, अस्वापयिष्यः, अस्वापयिष्यतम्, अस्वापयिष्यत, अस्वापयिष्यम्, अस्वापयिष्याव, अस्वापयिष्याम। आत्मनेपदपक्षे अस्वापयिष्यत, अस्वापयिष्येताम्, अस्वापयिष्यन्त, अस्वापयिष्यथाः, अस्वापयिष्येथाम्, अस्वापयिष्यध्वम्, अस्वापयिष्ये, अस्वापयिष्यावहि, अस्वापयिष्यामहि। समीचीनम्। इति एतद्धातुगतः कश्चन विशेषो भवति। इदानीम् अग्रे अस्माभिः पूर्वम् अर्ति हुरि व्लीरि क्नुयि क्षमायतां पुग्णु अर्त्यादिभिः तत्र पुकः व्यवस्था अर्पयति अर्पयति इत्यादीनि रूपाणि साधितानि खलु। अपि च आताम् आकारान्तेभ्यः धातु आकारान्तानां धातूनामपि पुगागमः भवति इति खलु पूर्वं सूत्रं पठितं। तस्य अपवादः भवति युक् इति आगमः। परन्तु न सर्वेभ्यः धातुभ्यः कैश्चिदेव। अतः तद्युगागमविशेषः अस्माभिः अधुना अत्र पठिष्यते। तदर्थमग्रे सूत्रम् उपादीयते। व्याख्याता इङ्गयति शाच्छासा इति। मूले पश्यामश्चेत् शाच्छासा व्यावेपाञ्युक् इति इत्यस्ति। सूत्रे शाच्छासाह्वा व्यावेपाम् इति षष्ठ्यन्तं पदं भवति। षष्ठीविभक्तेः बहुवचनान्तं भवति। युक् इति प्रथमान्तं भवति। प्रथमाविभक्तेः एकवचनान्तं भवति। तत्र प्रथमस्य धातोः विग्रहं कुर्मश्चेत् क्षन्तव्यं प्रथमस्य पदस्य विग्रहं कुर्मश्चेत् शाश्च छाश्च साश्च ह्वाश्च व्याश्च वेश्च पाश्च साच्छासाह्वा वेपाः तेषां सा शाच्छासाह्वा वेपाम्। समीचीनम्। इतरेतरयोगद्वन्द्वसमासः भवति। युक् इति प्रथमान्तं भवति। व्याख्याता कथयति शोतनुकरणे इति धातुः अस्माभिः पूर्वं पठितः वर्तते खलु। तत्र दिवादिः एषः धातुः भवति। तदनन्तरं तत्र व्याख्याता कृते छोच्छेदने अयमपि दिवादिः भवति। सम्यक्। ततः शो अन्तकर्मणि एवं खलु अयं धातुः अपि दिवादिगणे पठितः। ततश्च हुञ् स्पर्धायां शब्दे च अयं भ्वादुः पठितः। तदनन्तरं व्येञ् इति धातुः पठ्यमानः वर्तते व्याख्यात्रा नाम सूत्रे पठितः वर्तते। व्ये इति व्या इति रूपेण व्ये इति अस्ति। सः संवर्णार्थकः भ्वादिगणे पठितः। कथयति येषां कृतात्वनिर्देशः एवं खलु। अग्रे कथयति व्येञ् तन्तुसन्ताने नाम येषां कृतात्वनिर्देशः नाम व्येञ् शा छा सा वा व्या एतेषां कति सन्ति एते शो छो शो ह्वेञ् अपि च ज्ञे एते पञ्च। एतेषाम् आत्वनिर्देशं विधाय अत्र रूपाणि कृतात्वनिर्देशः अत्र कृतः वर्तते इति भावः। ततः व्येञ् तन्तुसन्ताने इति कथयति। व्येञ् तन्तुसन्ताने पापाने भ्वादिः। व्येञ् तन्तुसन्ताने इत्यपि भ्वादिः पापाने इत्यपि भ्वादिः अत्र पठितः वर्तते। कथयति येषां द्वन्द्वात् षष्ठी बहुवचनं विग्रहस्तु कृतः एवं खलु। अतः तत्र सूत्रार्थं पश्यामश्चेत् शेषपूर्णेन सूत्रार्थः उक्तः वर्तते। किमुक्तम् णौ परे इति मूले णौ परे नाम एतेषां धातूनां णौ परतः युगागमः भवति इति भावः। तदेव शेषपूर्णमिति शेषपूर्णमिदमिति व्याख्याता कथयति एवं खलु।
णौ परित्युच्यते खलु। कुतः अनुवर्तते इति चेत् अर्ति ह्री व्ली री क्णुयि क्ष्माय्यातां पुङ्णौ इत्यस्मात् सूत्रादेव णौ इति अत्र अनुवर्तते। कथयति पुकोपवादः नाम आदन्तं धातोः आदन्तधर्मं पुरस्कृत्य यः पुगागमः प्रवर्तते णौ परतः तस्यायम् अपवादः भवति युगागमः। कथयति युकि ककार इति उकार उच्चारणार्थः इति य इति अवशिष्यते। कथयति कित्वात् अन्तागमः अर्थात् आद्यन्तौ टकितौ इति यत् पूर्वं पठितमस्ति। अग्रे च किं कथयति अत्र लुगुविकरणयोः लुगुविकरणस्य ग्रहणम् इति वचनात् पारक्षणे इति न गृह्यते। लुगुविकरण अलुगुविकरणयोः लुगुविकरणः कः गणः अदादिः तद्भिन्नः अलुगुविकरणः। अतः प्रकृते अलुगुविकरणः कः सम्पन्नः पाने भौवादिकः यत्र पिबति पिबतः पिबन्ति इत्यादीनि रूपाणि भवन्ति। परिभाषा अस्ति एषा का लुगुविकरण लुगुविकरण अर्थात् लुगुविकरणस्य अलुगुविकरणस्य च मध्ये नाम तत्र सदृशः धातुः दृश्यते यदि तर्हि अलुगुविकरण एव धातुः ग्राह्यः लुगुविकरणस्तु न ग्राह्यः इति भावः। कथयति इति वचनात् पारक्षणे इति न गृह्यते तस्य तु पालयतीति रूपम् अनुपदमेव वक्ष्यति तत्तु अग्रे वक्ष्यते इति भावः। एवं खलु इति अस्ति कश्चन विशेषः। तर्हि मूले क्रमशः सर्वस्यापि धातोः रूपाणि उच्यमानानि सन्ति। अतः वयमपि वदिष्यामः तत्र व्याख्यातादौ तदेव शोतनुकरणे इति धातुं गृह्णाति तत्र कथयति शाययति मूलेपि शाययति इति यतोहि शो णिच् इति स्थितिः भवति। तदनन्तरम् आदेच उपदेशेषिति इत्यनेन सूत्रेण ओकारस्य आत्वं भवति शा णिच् णिचः इ अवशिष्यते प्रकृतसूत्रेण केन शाच्छासाह्वाव्यावेपां युक् इत्यनेन सूत्रेण तत्र युगागमः भवति शाय इ शायि इति तत्र धातुः जायते। दैवादिकः इति अयं धातुः इति तत्र उक्तमेव अस्माभिः। अत्र लटि शाययति शाययतः शाययन्ति शाययसि शाययत्थः शाययथ शाययामि शाययाव शाययावः शाययामः आत्मनेपदपक्षे शाययसि नैव शाययते शाययेते शाययन्ते शायये कथं शाययसे शाययेथे शाययध्वे शायये शाययावहे शाययामहे लिटि परस्मैपदपक्षे शाययाञ्चकार शाययाञ्चक्रतुः शाययाञ्चक्रुः शाययाञ्चकर्थ शाययाञ्चक्रतुः शाययाञ्चक्र शाययाञ्चकार शाययाञ्चकर शाययाञ्चकृव शाययाञ्चकृम भुविलिटि शाययां बभूव शाययां बभूवतुः शाययां बभूवुः शाययां बभूविध शाययां बभूवतुः शाययां बभूव शाययां बभूव शाययां बभूविव शाययां बभूविम असिलिटि शाययामास शाययामासतुः शाययामासुः शाययामासिथ शाययामासतुः शाययामास शाययामास शाययामासिव शाययामासिम। ततः तत्र आत्मनेपदपक्षे शाययाञ्चक्रे शाययाञ्चक्राते शाययाञ्चक्रिरे शाययाञ्चकृषे शाययाञ्चक्राथे शाययाञ्चकृढ्वे शाययाञ्चक्रे शाययाञ्चकृवहे शाययाञ्चकृमहे भुविलिटि क्षन्तव्यः लुटि परस्मैपदपक्षे शाययिता शाययितारौ शाययितारः शाययितासि शाययितास्थः शाययितास्थ शाययितास्मि शाययितास्वः शाययितास्मः आत्मनेपदपक्षे शाययिता शाययितारौ शाययितारः शाययितासि शाययितास्थः शाययितास्थ शाययितास्मि शाययितास्वः शाययितास्मः क्षन्तव्य शाययितासे शाययितासाथे शाययिताद्वे शाययिताहे शाययितास्वहे शाययितास्महे इति आत्मनेपदपक्षे लुटि लृटि परस्मैपदपक्षे शाययिष्यति शाययिष्यतः शाययिष्यन्ति शाययिष्यसि शाययिष्यथः शाययिष्यथ शाययिष्यामि शाययिष्यावः शाययिष्यामः आत्मनेपदपक्षे
शाययिष्यते शाययिष्येते शाययिष्यन्ते शाययिष्यसे शाययिष्येथे शाययिष्यध्वे शाययिष्ये शाययिष्यावहे शाययिष्यामहे। ततः लोटि परस्मैपदपक्षे शाययतु शाययतात् शाययतां शाययन्तु शायय शाययतात् शाययतं शाययत शाययानि शाययाव शाययाम। आत्मनेपदपक्षे शाययतां शाययेतां शाययन्तां शाययस्व शाययेथां शाययध्वं शाययै शाययावहै शाययामहि। ततः लुङि परस्मैपदपक्षे अशाययत् अशाययताम् अशाययन् अशाययः अशाययतम् अशाययत अशाययम् अशाययाव अशाययाम। आत्मनेपदपक्षे अशाययत अशाययेताम् अशाययन्त अशाययथाः अशाययेथाम् अशाययध्वम् अशायये अशाययावहि अशाययामहि। ततः विधिलिङ्गि परस्मैपदपक्षे शाययेत् शाययेतां शाययेयुः शाययेः शाययेतं शाययेत शाययेयं शाययेव शाययेम। आत्मनेपदपक्षे शाययेत शाययेयातां शाययेरन् शाययेथाः शाययेयाथां शाययेध्वं शाययेय शाययेवहि शाययेमहि। आशीर्लिङ्गे परस्मैपदपक्षे शाय्यात् शाय्यास्तां शाय्यासुः शाय्याः शाय्यास्तं शाय्यास्ता शाय्यासं शाय्यास्व शाय्यास्म। आत्मनेपदपक्षे शाययीशीष्ट शाययीषीयास्तां शाययीषीरन् शाययीशीष्ठाः शाययीषीयास्थां शाययीषीढ्वं शाययीषीय शाययीषीवहि शाययीषीमहि। तदनन्तरं लुङि तत्र व्याख्यातः कथयति लुङि अशीषयत् इति रूपं भवति। नाम तद् अभ्यासकार्येण द्वित्वादिकम् अभ्यासकार्यादिकम् उपधाह्रस्वः सन्नोल्लग्निचङ्परेणोल्लविति सन्नोदभावः सन्न्यतः इति त्वन्दीरुहलभः इति दीर्घादिकं कृत्वा परस्मैपदपक्षे अशीषयत् अशीषयताम् अशीषयन् अशीषयः अशीषयतम् अशीषयत अशीषयम् अशीषयाव अशीषयाम। आत्मनेपदपक्षे अशीषयत अशीषयेताम् अशीषयन्त अशीषयथाः अशीषयेथाम् अशीषयध्वम् अशीषये अशीषयावहि अशीषयामहि। ततः आम् आत्मनेपदपक्षे रूपाणि उक्तानि खलु, परस्मैपदपक्षे अपि उक्तानि आत्मनेपदपक्षे अपि उक्तानि। ततः लृङि परस्मैपदपक्षे तत्र अशाययिष्यत् अशाययिष्यताम् अशाययिष्यन् अशाययिष्यः अशाययिष्यतम् अशाययिष्यत अशाययिष्यम् अशाययिष्याव अशाययिष्याम। आत्मनेपदपक्षे अशाययिष्यत अशाययिष्येताम् अशाययिष्यन्त अशाययिष्यथाः अशाययिष्येथाम् अशाययिष्यध्वम् अशाययिष्ये अशाययिष्यावहि अशाययिष्यामहि। ततः अग्रे तत्र आम् अग्रिमः धातुः सूत्रे अस्ति छो छेदने दैवादिकः भवति। अयमपि अस्यापि णिचि युकि च छायि इति धातुः भवति। छाययति इति मूले एकं रूपं दत्तमस्ति। व्याख्याता अपि कथयति छाययतीति। लुङि तु अचिच्छयत् इति एकं रूपं व्याख्यात्र उक्तं वर्तते। रूपाणि क्रमशः वदामः। तत्र आम् छाययति छाययतः छाययन्ति छाययसि छाययथः छाययथ छाययामि छाययावः छाययामः। आत्मनेपदपक्षे छाययते छाययेते छाययन्ते छाययसे छाययेथे छाययध्वे छायये छाययावहे छाययामहे। ततः लिटि परस्मैपदपक्षे छाययाञ्चकार छाययाञ्चक्रतुः छाययाञ्चक्रुः छाययाञ्चकर्थ छाययाञ्चक्रतुः छाययाञ्चक्र छाययाञ्चकार छाययाञ्चकर छाययाञ्चकृव छाययाञ्चकृम। भुविलिटि छाययां बभूव छाययां बभूवतुः छाययां बभूवुः छाययां बभूविथ छाययां बभूवथुः छाययां बभूव छाययां बभूव छाययां बभूविव छाययां बभूविम। सम्यक्। असिलिटि छाययामास छाययामासतुः छाययामासुः छाययामासिथ छाययामासथुः छाययामास
छाययामास छाययामासि व छाययामासिम। लुटि परस्मैपदपक्षे नैव आत्मनेपदपक्षे लिटि छाययाञ्चक्रे छाययाञ्चक्राते छाययाञ्चक्रिरे छाययाञ्चकृषे छाययाञ्चकृड्वे छाययाञ्चक्रे छाययाञ्चकृड्वे मध्यमपुरुषे पुनः वदामि छाययाञ्चकृषे छाययाञ्चक्राथे छाययाञ्चकृड्वे छाययाञ्चक्रे छाययाञ्चकृवे छाययाञ्चकृमे। लुटि परस्मैपदपक्षे छाययिता छाययितारौ छाययितारः छाययितासि छाययितास्थः छाययितास्था छाययितास्मि छाययितास्वः छाययितास्मः। आत्मनेपदपक्षे छाययिता छाययितारौ छाययितारः छाययितासे छाययितासाथे छाययिताद्वे छाययिताहे छाययितास्वहे छाययितास्महे। लृटि परस्मैपदपक्षे छाययिष्यति छाययिष्यतः छाययिष्यन्ति छाययिष्यसि छाययिष्यथः छाययिष्यथ छाययिष्यामि छाययिष्यावः छाययिष्यामः। आत्मनेपदपक्षे छाययिष्यते छाययिष्येते छाययिष्यन्ते छाययिष्यसे छाययिष्येथे छाययिष्यद्वे छाययिष्ये छाययिष्यावहे छाययिष्यामहे। ततः लोटि परस्मैपदपक्षे छाययतु छाययतात् छाययतां छाययन्तु छायय छाययतात् छाययतं छाययता छाययानि छाययाव छाययाम। आत्मनेपदपक्षे छाययतां छाययेतां छाययन्तां छाययस्व छाययेथां छाययध्वं छाययै छाययावहै छाययामहै। ततः लुङि परस्मैपदपक्षे अच्छाययत् अच्छाययताम् अच्छाययन् छे च इति तुगागमं तत्र भवन्तः पश्यन्तः भवन्तु, तस्य प्रवृत्तिः भविष्यत्येव। अस्तु। अच्छाययः अच्छाययतम् अच्छाययत अच्छाययम् अच्छाययाव अच्छाययाम। आत्मनेपदपक्षे अच्छाययता अच्छाययेताम् अच्छाययन्त अच्छाययथाः अच्छाययेथाम् अच्छाययध्वम् अच्छायये अच्छाययावहि अच्छाययामहि। ततः विधिनिः परस्मैपदपक्षे छाययेत् छाययेयात नैव छाययेत् छाययेतां छाययेयुः छाययेः छाययेतं छाययेत छाययेम छाययेव छाययेम छाययेयं छाययेव छाययेम। आत्मनेपदपक्षे छाययेत छाययेयातां छाययेरन् छाययेथाः छाययेयाथां छाययेध्वम् छाययेय छाययेवहि छाययेमहि। ततः आशीर्लिङ्गे परस्मैपदपक्षे छाय्यात् छाय्यास्तां छाय्यासुः छाय्याः छाय्यास्तं छाय्यास्ता छाय्यासं छाय्यास्व छाय्यास्म। आत्मनेपदपक्षे छाययिषीष्ट छाययिषीयास्तां छाययिषीरन् छाययिषीष्ठाः छाययिषीयास्थां छाययिषीढ्वं छाययिषीय छाययिषीवहि छाययिषीमहि। ततः लुङि परस्मैपदपक्षे रूपं दत्तमस्ति अचिच्छयत्। अग्रे वदामः अचिच्छयताम् अचिच्छयन् अचिच्छयः अचिच्छयतम् अचिच्छयत अचिच्छयम् अचिच्छयाव अचिच्छयाम। आत्मनेपदपक्षे तत्र अचिच्छयत अचिच्छयेताम् अचिच्छयन्त अचिच्छयथाः अचिच्छयेथाम् अचिच्छयध्वम् अचिच्छये अचिच्छये अचिच्छयावहि अचिच्छयामहि इति व्याख्यात्र अचिच्छयत् इति रूपं दत्तमस्ति। अग्रे धातुः वर्तते षो अन्तकर्मणि। अस्य अयमपि दैवादिक एव वर्तते धातुः। अस्य अपि नाम धात्वादेशः सः इत्यनेन आदौ तु षकारस्य सकारः भवति। तदनन्तरं तत्र णिचि युकि च सायि इति धातुः सम्पन्नः भवति। सायि इति धातोः लटि परस्मैपदपक्षे साययति साययतः साययन्ति साययसि साययथः साययथ साययामि साययावः साययामः। आत्मनेपदपक्षे साययते साययेते साययन्ते साययत्से साययेथे साययध्वे सायये साययावहे साययामहे।
ततः लीटि परस्मैपदपक्षे साययांचकार साययांचक्रतुः साययांचक्रुः साययांचकर्थ साययांचकृथुः साययांचक्र साययांचकार साययांचकर साययांचकृव साययांचकृम। ततः भुविलिटि साययां बभूव साययां बभूवतुः साययां बभूवुः साययां बभूविथ साययां बभूवथुः साययां बभूवथ साययां बभूव साययां बभूव साययां बभूविव साययां बभूविम। असिलिटि साययामास साययामासतुः साययामासुः साययामासिथ साययामासथुः साययामास साययामास साययामासिव साययामासिम। आत्मनेपदपक्षे साययांचक्रे साययांचक्राते साययांचक्रिरे साययांचकृषे साययांचक्राथे साययांचकृभ्वे साययांचक्रे साययांचकृवहे साययांचकृमहे इति इमानि अत्र रूपाणि भवन्ति। लुटि परस्मैपदपक्षे साययिता साययितारौ साययितारः साययितासि साययितास्थः साययितास्थ साययितास्मि साययितास्वः साययितास्मः। आत्मनेपदपक्षे साययिता साययितारौ साययितारः साययितासे साययितासाथे साययिताध्वे साययिताहे साययितास्वहे साययितास्महे। लृटि परस्मैपदपक्षे साययिष्यति साययिष्यतः साययिष्यन्ति साययिष्यसि साययिष्यथः साययिष्यथ साययिष्यामि साययिष्यावः साययिष्यामः। आत्मनेपदपक्षे साययिष्यते साययिष्येते साययिष्यन्ते साययिष्यसे साययिष्येथे साययिष्यध्वे साययिष्ये साययिष्यावहे साययिष्यामहे। लोटि परस्मैपदपक्षे साययतु साययतात् साययतात् साययतु साययतात् साययतां साययन्तु सायय साययतात् साययतं साययत साययानि साययाव साययाम। आत्मनेपदपक्षे साययतां साययेतां साययन्तां साययस्व साययेथां साययध्वं साययै साययावहै साययामहै। लङि परस्मैपदपक्षे असाययत् असाययताम् असाययन् असाययः असाययतम् असाययत असाययम् असाययाव असाययाम। आत्मनेपदपक्षे असाययत असाययेताम् असाययन्त असाययथाः असाययेथाम् असाययध्वम् असायये असाययावहि असाययामहि। विधिलिङ्गि परस्मैपदपक्षे साययेत् साययेतां साययेयुः साययेः साययेतं साययेत साययेयं साययेव साययेम। आत्मनेपदपक्षे साययेत साययेयातां साययेरन् साययेथाः साययेयाथां साययेध्वं साययेय साययेवहि साययेमहि। ततः आशीर्लिङ्गि परस्मैपदपक्षे साय्यात् साय्यास्तां साय्यासुः साय्याः साय्यास्तं साय्यास्त साय्यासं साय्यास्व साय्यास्म। आत्मनेपदपक्षे साययिषीष्ट साययिषीयास्थां नैव साययिषीयास्तां साययिषीरन् साययिषीष्ठाः साययिषीयास्थां साययिषीढ्वं साययिषीय साययिषीवहि साययिषीमहि। लुङि तु असीषयत् इति रूपं प्रदत्तं वर्तते। परस्मैपदपक्षे रूपं परस्मैपदम् इदं रूपं वर्तते, परस्मैपदीदं रूपं वर्तते। अस्य सर्वाणि रूपाणि वदामः। असीषयत् असीषयताम् असीषयन् असीषयः असीषयतम् असीषयत असीषयम् असीषयाव असीषयाम। आत्मनेपदपक्षे असीषयत असीषयेताम् असीषयन्त असीषयथाः असीषयेथाम् असीषयध्वम् असीषये असीषयावहि असीषयामहि इति इमानि रूपाणि भवन्ति। लृङि परस्मैपदपक्षे असाययिष्यत् असाययिष्यताम् असाययिष्यन् असाययिष्यः असाययिष्यतम् असाययिष्यत असाययिष्यम् असाययिष्याव असाययिष्याम। आत्मनेपदपक्षे असाययिष्यत असाययिष्येताम् असाययिष्यन्त असाययिष्यथाः असाययिष्येथाम् असाययिष्यध्वम् असाययिष्ये असाययिष्यावहि असाययिष्यामहि। ततः लोटि परस्मैपदपक्षे
साययतु साययतात् साययतां साययन्तु। क्षन्तव्य लृङि रूपाणि सम्पन्नानि खलु तावदेव। सम्पन्नानि अस्य धातोः रूपाणि। अग्रे हुञ् इति धातुः दृश्यते। अयं धातुः अस्माभिः भुवादिगणे पठितः, यस्य च कृतात्वनिर्देशः अत्र वर्तते ह्वा इति रूपेण। अस्य णिचि आत्वे युकि ह्वायि, आत्वं तदेव आदेश उपदेशे इत्यनेन ह्वायि इति धातुः भवति। अतः अत्र नाम वस्तुतः शुद्धस्य धातोः रूपाणि तु ह्वयति ह्वयतः ह्वयन्ति इति भवति। ह्वायि इति यद्रूपं वर्तते, नाम अण्यन्तः यः धातुः वर्तते तस्य तु लटि परस्मैपदपक्षे ह्वाययति इति। अतः आङ् उपसर्गपूर्वकतया आह्वानं यदि कारयति कोऽपि तर्हि आह्वाययते इति वक्तव्यम्। नैव आह्वाययति इति वक्तव्यं। ते इति आत्मनेपदत्वं तु स्पर्धार्थे भवति, तत्तु स्पर्धायामाङ्गः इति अग्रे पठिष्यते। आह्वयति इति अण्यन्तः प्रयोगः, आह्वाययति इति ण्यन्तावस्थापन्नः प्रयोगः। ह्वाययति इति मूले दत्तमस्ति। वयम् अनुपसर्गत्वेन एव अस्य रूपाणि कथयामः, यतः मूलेपि तथैव अस्ति। अतः लटि परस्मैपदपक्षे ह्वाययति ह्वाययतः ह्वाययन्ति ह्वाययसि ह्वाययथः ह्वाययथ ह्वाययामि ह्वाययावः ह्वाययामः। आत्मनेपदपक्षे ह्वाययते ह्वाययेते ह्वाययन्ते ह्वाययसे ह्वाययेथे ह्वाययध्वे ह्वायये ह्वाययावहे ह्वाययामहे। लिटि परस्मैपदपक्षे ह्वाययाञ्चकार ह्वाययान् लिटि परस्मैपदपक्षे ह्वाययाञ्चकार ह्वाययाञ्चक्रतुः ह्वाययाञ्चक्रुः ह्वाययाञ्चकर्थ ह्वाययाञ्चक्रथुः ह्वाययाञ्चक्र ह्वाययाञ्चकार ह्वाययाञ्चकर ह्वाययाञ्चकृव ह्वाययाञ्चकृम। भुविलिटि ह्वाययां बभूव ह्वाययां बभूव ह्वाययां बभूवत्लुः ह्वाययां बभूवुः ह्वाययां बभूविथ ह्वाययां बभूवत्थुः ह्वाययां बभूव ह्वाययां बभूव ह्वाययां बभूविव ह्वाययां बभूविम। असिलिटि ह्वाययामास ह्वाययामासतुः ह्वाययामासुः ह्वाययामासिथ ह्वाययामासथुः ह्वाययामास ह्वाययामास ह्वाययामासिव ह्वाययामासिम। ततः आत्मनेपदपक्षे ह्वाययाञ्चक्रे ह्वाययाञ्चक्राते ह्वाययाञ्चक्रिरे ह्वाययाञ्चक्रिषे ह्वाययाञ्चक्राथे ह्वाययाञ्चक्रिड्वे ह्वाययाञ्चक्रे ह्वाययाञ्चक्रिवहे ह्वाययाञ्चक्रिमहे। लुटि परस्मैपदपक्षे ह्वाययिता ह्वाययितारौ ह्वाययितारः ह्वाययितासि ह्वाययितास्थः ह्वाययितास्थ ह्वाययितास्मि ह्वाययितास्वः ह्वाययितास्मः। आत्मनेपदपक्षे ह्वाययिता ह्वाययितारौ ह्वाययितारः ह्वाययितासे ह्वाययितासाथे ह्वाययिताध्वे ह्वाययिताहे ह्वाययितास्वहे ह्वाययितास्महे। ततः लृटि परस्मैपदपक्षे ह्वाययिष्यति ह्वाययिष्यतः ह्वाययिष्यन्ति ह्वाययिष्यसि ह्वाययिष्यथः ह्वाययिष्यथ ह्वाययिष्यामि ह्वाययिष्यावः ह्वाययिष्यामः। आत्मनेपदपक्षे ह्वाययिष्यते ह्वाययिष्येते ह्वाययिष्यन्ते ह्वाययिष्यसे ह्वाययिष्येथे ह्वाययिष्यध्वे ह्वाययिष्ये ह्वाययिष्यावहे ह्वाययिष्यामहे। लोटि परस्मैपदपक्षे ह्वाययतु ह्वाययतात् ह्वाययतां ह्वाययन्तु ह्वायय ह्वाययतात् ह्वाययतं ह्वाययत ह्वाययानि ह्वाययाव ह्वाययाम। आत्मनेपदपक्षे ह्वाययतां ह्वाययेतां ह्वाययन्तां ह्वाययस्व ह्वाययेथां ह्वाययध्वं ह्वाययै ह्वाययावहै ह्वाययामहै। ततः लङि परस्मैपदपक्षे अह्वाययत् अह्वाययताम् अह्वाययन् अह्वाययः अह्वाययतम् अह्वाययत अह्वाययम् अह्वाययाव अह्वाययाम। आत्मनेपदपक्षे अह्वाययत अह्वाययेताम् अह्वाययन्त अह्वाययथाः अह्वाययेथाम् अह्वाययध्वम् अह्वायये अह्वाययावहि अह्वाययामहि। विधिलिङ्गि परस्मैपदपक्षे ह्वाययेत् ह्वाययेताम् अह्वाययेयुः ह्वाययेः ह्वाययेतं ह्वाययेत ह्वाययेयं ह्वाययेव ह्वाययेम। आत्मनेपदपक्षे
ह्वाययेत ह्वाययेयातां ह्वाययेरन् ह्वाययेथाः ह्वाययेयाथां ह्वाययेध्वं ह्वाययेय ह्वाययेवहि ह्वाययेमहि। आशीलिङ्गे परस्मैपदपक्षे ह्वायात् ह्वायास्तां ह्वायासुः ह्वायाः ह्वायास्तं ह्वायास्त ह्वायासं ह्वायास्व ह्वायास्मात्। पुनःपदपक्षे ह्वाययीषीष्ट ह्वाययीषीयास्तां ह्वाययीषीरन् ह्वाययीषीष्ठाः ह्वाययीषीयास्थां ह्वाययीषीढ्वं ह्वाययीषीय ह्वाययीषीवहि ह्वाययीषीमहि इति आशीलिङ्गिरूपाणि भवन्ति। लुङि तु अत्र कश्चन विशेषः वक्ष्यते, तं विशेषं वयमग्रे पठिष्यामः। अद्यतनपाठः तावदत्रैव उपसंह्रियते। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवन्तो ष्टूयमानोऽप्यगुणो विभुर्विजयतेतराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च णिच् प्रकरणस्यास्य अस्माकं क्रमे एषः अष्टमः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।